नवेभ्यः अद्य समासवर्गस्य षष्ठः पाठः। अद्य वयं षष्ठी तत्पुरुषः तथा सप्तमी तत्पुरुषः एतयोः समासयोः नियमान् उदाहरणानि च पश्यामः। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। सामान्य तत्पुरुषस्य सप्त प्रभेदाः भवन्ति। येषां साधारणनियमाः अस्माभिः अधीयमानाः सन्ति। तत्र प्रथमा तत्पुरुषः, द्वितीया, तृतीया, चतुर्थी, पंचमी इत्येवं पञ्चप्रभेदाः दृष्टाः। गतवर्गे चतुर्थी तत्पुरुषस्य विषये ज्ञातवन्तः। चतुर्थ्यन्तस्य पदस्य बलि, हित, सुख, रक्षित एतैः शब्दैः सह समासः भवति। यथा भूतेभ्यः बलिः भूतबलिः इति। अपरञ्च चतुर्थ्यन्तस्य अर्थशब्देन सह समासः भवति। अर्थशब्देन समासे तत्र लिङ्गत्रये अपि समस्तपदं भवति। बालाय इति चतुर्थ्यर्थे बालार्थः, बालार्था, बालार्थम् इति लिङ्गत्रये अपि भवति। बालार्थः स्यूतः, बालार्था कूपी, बालार्थं पुस्तकम् इत्येवं विशेष्यस्य लिङ्गं वचनं च आश्रित्य तत्र समस्तपदस्य लिङ्गं वचनं च भवति। तथैव पञ्चमी तत्पुरुषस्यापि नियमः अधीतः। तत्र पञ्चम्यन्तस्य शब्दस्य भय, भीत, भीति, भी एतैः शब्दैः सह समासः भवति। तत्र पञ्चमी तत्पुरुषः इति ज्ञातवन्तः। षष्ठी तत्पुरुषः अत्यन्तं सरलः समासः, सरलतमः समासः, यतोहि अत्र नियमः नास्ति। षष्ठ्यन्तं सुबन्तेन समस्यते। यत्र परस्पर अन्वयः अस्ति तत्र षष्ठी विभक्त्यन्तस्य सुबन्तेन एतावत् पर्यन्तं यद्यद् दृष्टं तत्र पूर्वपदे वा उत्तरपदे वा नियमाः आसन्। यथा पूर्व, पर, परार्ध इत्यादयः शब्दाः एव भवेयुः, अथवा श्रित, अतीत, गत, अथवा क्त प्रत्ययान्तः, अथवा बलि, हित, सुख, रक्षित इत्येवं नियमः आसीत्। षष्ठी तत्पुरुष समासे तथा नियमः नास्ति। यथा षष्ठी विभक्तिः प्रायेण बहुत्र उपयोक्तुं शक्यते, एवमेव षष्ठी तत्पुरुषः प्रायेण सर्वत्र, यत्र अन्यः कोऽपि समासः नास्ति तत्र सामान्यतः षष्ठी तत्पुरुषः भवितुम् अर्हति। सम्बन्धः केवलम् अपेक्ष्यते उभयोः पदयोः। देवस्य आलयः देवालयः, देशस्य सेवा देशसेवा, राज्ञः पुत्रः राजपुत्रः, कथायाः कथनं कथाकथनं, गुरोः दक्षिणा गुरुदक्षिणा। अत्र केनचित् गतवर्गे पृष्टं गुरवे दक्षिणा इति। यदा केवलं प्रयोगं कुर्मः तदा चतुर्थी विभक्तिः उपयोक्तुं शक्यते, किन्तु तत्र चतुर्थी तत्पुरुषः न भवति, सूत्रं नास्ति। अतः गुरोः दक्षिणा गुरुदक्षिणा, गुरुसम्बन्धिनी दक्षिणा इत्येव विग्रहः क्रियते। षष्ठी तत्पुरुषः सामान्यतः सर्वत्र भवति, विशेषनियमः इति कोऽपि नास्ति। अत्र कानिचन पदानि उच्यन्ते, तेषां विग्रहवाक्यं वक्तव्यं। धर्मक्षेत्रम्, अंबिली रामचन्द्रन्। नमस्ते। धर्मस्य क्षेत्रं, धर्मस्य क्षेत्रं, धर्मक्षेत्रम् उत्तमं। धर्मस्य क्षेत्रं पाण्डवानीकं। लता भगिनी। नमस्ते भगिनी। पाण्डवानाम् अनीकं। सम्यक्, पाण्डवानाम् अनीकं, पाण्डवानीकम्। अनीकम् इत्युक्ते सेना इत्यर्थः। पाण्डवानां सेना, पाण्डवसेना। अन्ये केऽपि वक्तुम् इच्छन्ति? यैः एतावता
नोक्तं। शोभा भगिनी। आम्। पाण्डुपुत्राणां पाण्डोः पुत्राणां पाण्डोः पुत्राः तेषां पुत्राणां। पाण्डोः पुत्राः पाण्डुपुत्राः तेषां। सम्यक्। स्वजनः चन्द्रशेखरन् महोदय। स्वस्य जनः। स्वस्य जनः स्वजनः। सम्यक्। स्वस्य जनः। कुलक्षयः ज्योति भगिनी। श्रूयते वा? श्रूयते। कुलस्य क्षयः कुलक्षयः। सम्यक्। कुलस्य क्षयः कुलक्षयः। उत्तमम्। अग्रे मित्रद्रोहः जयश्री भगिनी। मित्रस्य द्रोहः। मित्रस्य द्रोहः मित्रद्रोहः। सम्यक्। ज्ञातं स्यात् एतत्तु एवमेव भगवद्गीतायाः प्रथमाध्याये एतानि सर्वाणि पदानि सन्ति। धर्मक्षेत्रे कुरुक्षेत्रे दृष्ट्वा तु पाण्डवानीकम् इत्यादि सर्वाणि पदानि। यत्र कुत्रापि एकं भागं स्वीकुर्मः निश्चयेन द्वित्राः षष्ठी समासाः तत्र भवन्त्येव। तत्र एतन्नास्ति। अनीकं नाम किम्? अनीकम् इत्युक्ते सेना इत्यर्थः, आर्मी इत्यर्थः। तत्र तेषाम् एट्सेट्रा तत्र कथं स्थापनीयम् इति द्वित्राभ्यां पृष्टं। पूर्वमपि उक्तमासीत् यत्र समस्तपदस्य अन्यविभक्तिः अस्ति, प्रथमा विभक्तौ अस्ति चेत्, वस्तुतः अत्र मया धर्मक्षेत्रम् इति दत्तं। मूले किमस्ति? धर्मक्षेत्रे कुरुक्षेत्रे इत्यस्ति। तत्र धर्मक्षेत्रे इत्यस्ति चेत् धर्मस्य क्षेत्रं तस्मिन्। यत्र समस्तपदस्य प्रयोगः प्रथमाम् अतिरिच्य अन्यासु विभक्तिषु क्रियते तत्र विभक्तिं बोधयितुं सर्वनामपदस्य उपयोगः क्रियते। पाण्डुपुत्राणाम् इत्यत्र षष्ठी विभक्तिः अस्ति, अतः तेषाम्। स्वजनं हि कथं हत्वा इति स्वजनम् इति दीयते चेत् स्वस्य जनः तं। मित्रद्रोहे च पातकम्। सो मित्रद्रोहे इत्यस्ति चेत् मित्राणां द्रोहः तस्मिन्। यत्र समस्तपदस्य विभक्तिः प्रथमा भिन्ना भवति तत्र विभक्तेः सूचनार्थम् अस्माभिः सर्वनामपदस्य उपयोगः क्रियते। अग्रे गच्छामः। अत्र एकः सामान्यनियमः वक्तुम् इष्यते। यदा अस्मद् युष्मद् शब्दयोः समासः क्रियते तत्र कश्चित् विशेषः अस्ति। तत्र एकवचने विग्रहः इत्युक्ते एकवचनान्तस्य समासः चेत् त्वत् मत् इति आदेशः भवति। वस्तुतः प्रातिपदिकं तु अस्मद् युष्मद् इत्येव। तत्र एकवचनान्तस्य समासः चेत् तत्र भेदः भवति एतयोः शब्दयोः एव। इदानीमेव उक्तं विग्रहे वचनं यत्किं वा भवतु समस्तपदं समानं भवति। दुष्टात् भीतिः, दुष्टाभ्यां भीतिः, दुष्टेभ्यः भीतिः इति समानं, 99% समानं। किन्तु अस्मद्युष्मद् शब्दयोः विषये यत्र समासः क्रियते तत्र भेदः भवति। यथा तव पुत्रः इत्युक्ते त्वत् पुत्रः इति, युवयोः पुत्रः युष्मत् पुत्रः। एकवचनान्तं चेत् त्वत् मत् एतयोः प्रयोगः भवति। द्विवचने बहुवचने वा युष्मत् अस्मत् इत्येव भवति। एवमेव मम गृहं मद्गृहम्, अस्माकं गृहम् अस्मद्गृहम्, त्वया कृतं त्वत् कृतं, युष्माभिः कृतं युष्मत् कृतं, मह्यम् इदं मदर्थम्, अस्मभ्यम् इदं अस्मदर्थम्। सो तत्र भेदः अस्ति।
त्वत् मत् इति उपयोगः क्रियते चेत् एकवचनम् एव इति ज्ञायते। द्विवचने बहुवचने वा मूलं प्रातिपदिकं यदस्ति तस्य उपयोगः क्रियते। विशेषनियमः अस्ति। अतः त्वत् मत् इति आदेशः एकवचने एव भवति, सर्वेषु समासेषु भवति। केवलं षष्ठी तत्पुरुषे इति नास्ति, सर्वेषु समासेषु अयं भेदः भवति। अत एव त्वया कृतं तृतीया तत्पुरुषः, मह्यं चतुर्थी तत्पुरुषः, सर्वेषु समासेषु यदि पूर्वपदम् अस्मद् शब्दः अथवा युष्मत् शब्दः अस्ति तदा एकवचनान्तं चेत् त्वत् मत् इति भवति, नो चेत् युष्मत् अस्मत् इति भवति। अन्येषां शब्दानां न भवति। भवता कृतं भवत् कृतं, भवद्भिः कृतं भवत् कृतम्, उभयत्रापि प्रातिपदिकं भवत् इत्येव, अतः तदेव भवति। युष्मद् अस्मद् एतयोः एव विशेषः भवति। अतः भवता कृतं, भवद्भ्यां कृतं, भवद्भिः कृतं सर्वमपि भवत् कृतमेव। एवमेव भवते इदं, भवद्भ्यः इदम् उभयमपि भवदर्थम् इत्येव, भेदः नास्ति। एतयोः शब्दयोः विषये भेदः भवति। सम्यक् कयचिदुच्यते। मन्मना भव मद्भक्तः, मद्याजी मां नमस्कुरु। सर्वत्र मत् इति आदेशः भवति। केवलं समासेन तद्धितप्रत्ययेषु अपि भवति वस्तुतः। मदीयम्, अस्मदीयम्। मदीयम् इत्युक्ते मम इत्येव अर्थः। अस्मदीयम् इति तु अस्माकम् इत्यर्थः। समासे तद्धिते उभयत्रापि अयं भेदः अस्ति। त्वत् मत् इति यत्र भवति तत्र एकवचनं, युष्मद् अस्मद् इति यत्र भवति तत्र द्विवचनं वा बहुवचनं वा तत्र भेदः वक्तुं न शक्यते। पञ्चमी विभक्तौ किं भवति इति चेत् तदेव भवति। मद्भीतिः अस्मद्भीतिः। यदि मम कारणेन भीतिः अस्ति तर्हि मद्भीतिः, यदि अस्माकं कारणेन भीतिः अस्ति तर्हि अस्मद्भीतिः। एकवचने त्वत् मत्, बहुवचने युष्मद् अस्मत् इति भवति। अत्र इदानीम् एतदाधारेण समस्तपदं वदन्तु। तव दासः। You have to unmute yourself. Sorry. त्वत् दासः। त्वद्दासः। सम्यक्। तव दासः, त्वद्दासः। त्वद्दास दास चरमावधि दास दास, दासस्य दास इति मां स्मरलोकनाथ इति कश्चित् श्लोकः अस्ति मुकुन्दमालायां। त्वद्दास, तव दासः, त्वद्दासः। युष्माकम् अपेक्षा। रोहन् महोदय। नमो नमः। युष्माकम् अपेक्षा, युष्मदपेक्षा। युष्मदपेक्षा। सम्यक्। युष्माकम् अपेक्षा, युष्मदपेक्षा। आवयोः मैत्री। रामानुजम्। आवयोः is अस्मद् मैत्री। सन्धिः भवति चेत् अस्मद् अस्मद् इद् and I my okay. Oh, अस्मन् मैत्री। सम्यक्। अस्मन् मैत्री अनुनासिकसन्धिः। अस्मद् मैत्री इत्यपि भवति। अनुनासिकसन्धि इस् ऑप्शनल, सो अस्मद् मैत्री और अस्मन् मैत्री। मम निवासः। प्रिया भगिनी। मन्निवासः। मन्निवासः। सम्यक्। मत् निवासः, मन्निवासः। अस्माकं कर्तव्यं। सुब्रह्मण्यं महोदय। अस्माकं कर्तव्यम्। अस्मत् कर्तव्यं। सम्यक्। अस्मत् कर्तव्यम्, अस्माकं कर्तव्यम्, अस्मत् कर्तव्यम्। मम दायित्वम्। मत् दायित्वं, मद्दायित्वं। दायित्वं, मम दायित्वं, मद्दायित्वं। सर्वत्रापि मत् कर्तव्यम्, अस्मत् कर्तव्यं,
मन्निवासः अस्मन्निवासः विग्रहवाक्यस्य वचनम् आश्रित्य भेदः भवति। तत्र युष्माकम् इत्यत्र वस्तुतः मकारः भवेत् न तु अनुस्वारः। सत्यम्, अनुस्वारः न भवति, युष्माकम् अपेक्षा इत्येव। अस्तु, अयं नियमः अवगतः किल? एकवचनं चेत् त्वत् मत्, नो चेत् युष्मत् अस्मत् इति भवति। अग्रिमः सामान्य तत्पुरुषे अन्तिमः समासः सप्तमी तत्पुरुषः। अत्र सप्तम्यन्तस्य पदस्य निपुण पटु समर्थ कुशल शूर, अत्र this is not an exhaustive list. अस्मिन् अर्थे ये शब्दाः, something which says very good at, skilled at. So निपुणः, पटुः, समर्थः, कुशलः, शूरः, चतुरः, पण्डितः, एवं अर्थे ये शब्दाः। एवमेव धूर्तः, कितवः, शौण्डः, these again they mean skilled. अत्रापि अर्थः स एव, धूर्तः, कितवः, शौण्डः इत्युक्ते it is skilled and also cunning. Okay, there is a negative connotation associated to these words. Okay, यत्र प्रयोगं पश्यामः तदा ज्ञायते। शास्त्रे निपुणः, शास्त्रनिपुणः, शास्त्रेषु निपुणः, शास्त्रनिपुणः उभयं भवितुम् अर्हति। कार्ये कुशलः, कार्यकुशलः, अक्षेषु शौण्डः, अक्षशौण्डः, प्रसिद्धं पदमस्ति। शौण्डः इत्युक्ते चतुरः, चातुर्येण सह किञ्चित् धूर्तत्वमपि अस्ति इत्यर्थः। अक्षाः इत्युक्ते द्यूतक्रीडायां यद् उपयुज्यते, कन्नड भाषायां दाळ इति कथ्यते, तमिळ् भाषायां दायकट्टे इति। तत् काष्ठनिर्मितं वा लोहनिर्मितं वा, there are two dice, not that cubical dice. So there are rectangular, cuboidal dice which are normally used for the dice game in India. Like if you have seen Mahabharata with Shakuni, that is called aksha. Dyuta kridayaha sadhanam akshaha iti. Aksheshu shaundaha, dyuta kridayam nipunaha ityarthaha. It is, so the difference between nipuna and shaunda or kitava is that in both cases there is a skill, but the shaunda, kitava, dhurta, they have a slight negative connotation. So it is not just being good, it is being cunning at it. So difference between skilled or clever and cunning. Okay, so that is the difference. एवमेव स्त्रीषु धूर्तः, स्त्रीधूर्तः, मोहयित्वा वञ्चयति इत्यर्थः। एतादृशानां शब्दानां सप्तम्यन्तेन सह समासः भवति, स एव सप्तमी तत्पुरुष समासः। अत्र अभ्यासः, अत्र कानिचन उदाहरणानि दीयन्ते, तदनुगुणं स्वीयं किमपि वाक्यं रचयन्तु। यथा मम माता पाके कुशला, पाककुशला, पाके कुशला इति विग्रहः, पाककुशला इति समासः। मम पतिः पाठने समर्थः, पाठनसमर्थः। मम पुत्री चित्रकलायां निपुणा, चित्रकला निपुणा। किमपि पदम् उपयुज्य एकैकं वाक्यं, पञ्चशाणि वाक्यानि स्वीयानि वाक्यानि। मम पुत्रः क्रीडायां पटुः, क्रीडापटुः। अतः कुशलः कुशला, समर्थः समर्था, निपुणः निपुणा। पटुः इत्यत्र तु समानं भवितुम् अर्हति। अत्र कानिचन वाक्यानि, पञ्चशाणि वाक्यानि वक्तुं प्रयत्नं कुर्वन्तु। शोभा भगिनी, you have to unmute yourself. एतदेव उपयोजनं कृत्वा वा? तदेव, कुशला समर्थ इत्यादि उपयुज्य किमपि एकं वाक्यं। मम पुत्री नृत्ये कुशला, नृत्यकुशला। सम्यक्, उत्तमं। मम पुत्री नृत्ये कुशला, नृत्यकुशला। उत्तमम्। एवं मोहन महोदय।
हरि ओम्। हा मम मम पुत्री गाने निपुणा। गाननिपुणा। उत्तमं। गाने निपुणा, गाननिपुणा। चन्द्रशेखरन् महोदय। भवती व्याकरणे पटुः, व्याकरणपटुः। वाक्यं पदं शुद्धम्, अर्थः अन्वेति वा चिन्तनीयं। पद्मनाभन् महोदय। I was going to say the same thing. अध्यापिका व्याकरणसमर्था। सम्यक्। व्याकरणे समर्था, व्याकरणसमर्था। प्रिया भगिनी। मम पुत्री भाषणे कुशला। मम पुत्री भाषणे कुशला। सम्यक्। समस्तपदं भाषणकुशला। भाषणकुशला। उत्तमं। भाषणे कुशला, भाषणकुशला। केनचित् अन्यद् उत्तमम् उदाहरणं दत्तं। संस्कृते कोविदः, संस्कृतकोविदः। कोविदः इत्यस्य पण्डितः, निपुणः इत्येव अर्थः। एवं वाक्यानि रचयितुं शक्यन्ते। अन्यत्रापि सप्तमी तत्पुरुषसमासः भवति, विशिष्य क्तप्रत्ययान्तैः शब्दैः सह, यथा योगरतो वा भोगरतो वा इत्यादि अस्ति। योगे रतः, कार्ये निरतः, कार्यनिरतः इत्यादि समासः अपि भवति। तत्र विशिष्य नियमः नास्ति, अर्थमाश्रित्य तादृशसमासाः कदाचित् भवन्ति। एस्पेशली इन् द क्तप्रत्ययान्तैः सह तादृशसमासाः दृश्यन्ते। विशिष्य नियमः कोऽपि नास्ति, तत्र अर्थमाश्रित्य कदाचित् समासः भवति। पटुः इत्यस्य स्त्रीलिङ्गे किम् इति पृच्छ्यते। पटुः इति लिङ्गद्वये अपि उपयोक्तुं शक्यते, पट्वी इत्यपि अस्ति। अतः सा पटुः इत्यपि शुद्धं, सा पट्वी इत्यपि शुद्धं। पटुः पट्वी इति रूपद्वयमपि भवति स्त्रीलिङ्गे। बहुः बह्वी, मृदुः मृद्वी, उकारान्तानां गुणवाचकानां स्त्रीलिङ्गे उभयथा अपि भवति। बहवः बालिकाः, बह्व्यः बालिकाः, उभयमपि शुद्धं। बहुः बहु बहवः, बह्वी बह्व्यौ बह्व्यः इति उभयथा अपि भवति। हनुमान् वाक्पटुः। उत्तमं। वाचि पटुः, वाक्पटुः। सम्यक्। अत्र अन्यः उत्तमः प्रश्नः। मम मित्रं कार्यकुशलं, कार्यकुशलः किं शुद्धम् इति उभयोः प्रयोगः कर्तुं शक्यते। तत्र मित्रम् इति पदस्य एव विशेषणत्वेन यदा प्रयोगः क्रियते तदा कार्यकुशलम् इति अन्वेति, किन्तु तत्र व्यक्तेः लिङ्गं मनसि निधाय यदा वयं वदामः तदा कार्यकुशलः इत्यपि भवति। उभयथापि प्रयोगाः सन्ति। एतादृशं प्रयोगः यत्र अस्ति, यत्र विशेषण विशेष्ययोः लिङ्गभेदः भवति, एतादृशसन्दर्भे उभयं शक्यते। साक्षात् मित्रम् इत्यस्य विशेषणत्वे कार्यकुशलम् इति, किन्तु मित्रं कश्चित् अस्ति इति मनसि निधाय तस्य पुंस्त्वे अभिप्रेते कार्यकुशलः इति। अन्यदेकं गेहे एव शूरः, गेहशूरः इति। तत्र वस्तुतः संस्कृते गेहे शूरः इत्येव पदमस्ति। इट्स् एन् इडियोमेटिक् यूसेज्। तत्र निन्दा अपि यदा बोध्यते, we call it as idioms. So idioms are where there is something which is more than just the word which is being told. यदा गेहे शूरः इत्युच्यते इत्युक्ते तस्य वस्तुतः शौर्यं नास्ति, गृहे एव पराक्रमं प्रदर्शयति इति निन्दा अपि भासते। तत्र विशिष्टं रूपं भवति। गेहे शूरः, गेहे नर्दी इत्यादि पदानि एव सन्ति। सप्तमी समासे एवं पात्रे समितः इत्यस्ति। अलुक् समासः इति अग्रे वयं कदाचित् पठामः। तत्र पूर्वपदस्य विभक्तिः श्रूयते किल। वस्तुतः वयं प्रातिपदिकमेव स्वीकुर्मः,
तत्र पाके कुशला न भवति, पाककुशला पाककुशला इत्येव, किन्तु कदाचित् पूर्वपदस्य विभक्तिः श्रूयते। परस्मैपदम्, आत्मनेपदम्, युधिष्ठिरः, गेहे नर्दि इत्यादि तत्र विशेषः अस्ति अलुक् समासः इति। वयम् अग्रे पश्यामः अलुक् समासस्य विषये। तत्र तादृशपदानि सन्ति। पात्रे समिताः इत्यपि अस्ति। इत्युक्ते पात्रं, भोजनपात्रं, यदा भोजनपात्रम् अस्ति तदा एव आगच्छन्ति, कार्यार्थं कोऽपि ये न आगच्छन्ति, केवलं भोक्तुम् आगच्छन्ति। तत्र पात्रे समिताः, गेहे शूरः, गेहे नर्दि इत्यादि विशिष्टानि पदानि सन्ति। सरसिजम् इत्यत्रापि अलुक् समासः एव। सरसि जायते इति सरसिजम्। बहूनि सन्ति। अलुक् समासानां विषये अग्रे जानीमः। इदानीं वस्तुतः सप्तमी पर्यन्तम् अस्माभिः प्रथमायाः आरभ्य सप्तमी तत्पुरुषपर्यन्तं समासाः अधीताः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे, न गुरोः परमं शिशुरस्मि, गुरोर्मतिरस्ति, गुरौ मम पाहि गुरो। पद्मा भगिनी, प्रश्नः अस्ति वा? अस्ति, प्रश्नः अस्ति। वदतु। एतद् पटुः इत्यत्र स्त्रीलिङ्गे पट्टि इति भवति इति उक्तं, परन्तु दयालुः इत्यत्र कथं भवति? दयालुः, कृपालुः इति भवति चेत् कथं भवति? तत्र तु कृपालुः इत्येव, दयालुः इत्येव। तत्र विशिष्य प्रत्ययः अस्ति, आलुच् प्रत्ययः, तत्र समानं रूपं भवति, तत्र भेदः नास्ति। यत्र साक्षात् गुणवचनम् इति विशिष्य सूत्रमस्ति, अतः मृदु, पटु इत्यादि शब्दानाम् उभयथा अपि रूपाणि सन्ति। सर्वेषामपि उकारान्तानाम् इति न। मृदुः अपि एकः गुणः एव। मृद्वी भवति। न, मृदुः अपि गुणवाचकशब्दं किल? तदेव तत्र भवति, मृद्वी इति भवति। मृदुः मृद्वी, पटुः पट्वी इत्यादि भवति। क्षम्यताम्, दयालुः इत्यत्र न भवति। तत्र प्रायः प्रत्ययस्य एव एतत् स्यात्। अहं दृष्ट्वा वदामि। रामानुजं महोदय, प्रश्नः अस्ति मन्ये। रामेण हतः रामहतः भवति, महता रामेण हतः इति एकं वाक्यमस्ति चेत् रामेण हतः एतयोः पदयोः समासः न भवति वा? महता रामहतः इति न भवति। तत्र आदौ किं करणीयम् इत्युक्ते राम इति मास्तु, इदानीं शूरः इति चिन्तयामः। महान् शूरः महाशूरः, महाशूरेण हतः महाशूरहतः इति कर्तुं शक्यते, किन्तु महता शूरहतः इति न भवति। Okay, how do we know? No, that's a very obvious thing. How do we know ityukte, the thing is, यदा किमपि विशेषणं भवति, यथा उदाहरणार्थं सीतायाः पतिः इत्यस्ति, सीतापतिः इति भवति, किन्तु यदि सुन्दर्याः सीतायाः पतिः इति भवति, तत्र यदि वयं सुन्दर्याः सीतापतिः इति क्रियते, तत्र अर्थबोधः न भवति। Yes, I understand that. Okay. You understand that. So this is the same thing. किमर्थं न भवति इत्यत्रापि कारणम् अस्ति। वयम् अग्रे चर्चां कुर्मः। समासे प्राधान्यम् इत्यस्ति। अहं वस्तुतः आदौ वक्तुं न इष्टवती, किन्तु समासे प्राधान्यं कस्य इति अस्ति। यथा सीतापतिः इत्युक्ते पदद्वयम् अस्ति, सीता अस्ति, पतिः अस्ति। कस्य प्राधान्यम् इति पश्यामः चेत्, एकां क्रियां योजयामः चेत् सीतापतिः गच्छति, सीता गच्छति वा पतिः गच्छति वा,
पतिः गच्छति right? पतिः गच्छति अतः पतिः प्रधानः इत्युच्यते तत्र विशेषणं प्रधानस्यैव भवति गौणस्य न भवति अतः सुन्दरः सीतापतिः इति वक्तुं शक्नुमः तत्र सुन्दर इति विशेषणं पतिशब्देन सह अन्वयं प्राप्तुं शक्नोति किन्तु यत् अप्रधानम् अस्ति तस्य विशेषणं न भवति सः तु स्वभावः so by nature that since this apradhana the meaning of the apradhana is subsumed into the meaning of the pradhana meaning always takes over the moment you do a samasa the pradhana meaning takes over so now you cannot give a visheshana to that which is the apradhana within because it has already been as if it is dragged in by the pradhana. Okay. So it's a very interesting discussion, even the Bhashya has it. But the general rule is you can give a Visheshana to the Pradhana, not to the Apradhana. Okay, I understand that. So yeah, it didn't make sense because as you said, Saundaryaha Sitapati, right. अर्थबोधः न भवति किमर्थं न भवति इति चिन्तयामः चेत् तत्र तदेव कारणम्. Okay. धन्यवादः. सम्यक्. यदि कैश्चित् एतत् श्रुतं न अवगतम् अग्रे पुनः चर्चां कुर्मः चिन्ता मास्तु समासे किं प्रधानं किम् अप्रधानम् इति I didn't want to take it at the beginning. We will discuss that at the end because it's a very important concept in understanding how language works. Okay.